वदनं तीक्ष्णदंष्ट्राकरालम् रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रम् रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालं भेद्यम् रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि रामदूतं नमामि रामदूतं नमामि खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपम् खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशम् खं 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 कल्पवृक्षं मणिमयमकुटं मायास्वरूपम् खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि रामदूतं नमामि रामदूतं नमामि जिं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् जिं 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 सिद्धियोगं नतजवसदयम् आर्यपूजार्चिताङ्गम् जिं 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 सिंहनादम् अमृतकरतलम् आदियन्त्यप्रकाशम् जिं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि रामदूतं नमामि रामदूतं नमामि सं साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षम् सं सत्यगीतं सकलमुनिनुतं शास्त्रसम्पत्करीयम् सं सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपम् सं सावधानं सकलदिशयसं रामदूतं नमामि रामदूतं नमामि रामदूतं नमामि हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारम् हं हं अन्तरात्मं रविससनयं रम्यगम्भीरभीमम् हं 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 हट्टहासं सुरवरनिलयं मूर्ध्वरोमं कराळम् हं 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 हंसं सकलदिशयसं रामदूतं नमामि रामदूतं नमामि रामदूतं नमामि